ओम श्री गणेशाय नमः। श्री सूर्यार्या स्तोत्र। शुकतुंडच्छवे सवितुश्चंडरुचे पुंडरीकवनबन्धोः मण्डलमुदितं वन्दे कुण्डलमाखण्डलाशायाः। यस्योदयास्तसमये सुरमुकुटनिगृष्टचरणकमलोऽपि कुरुतेऽञ्जलिं त्रिनेत्रः स जयति धाम्नां निधिः सूर्यः। उदयाचलतिलकाय प्रणतोऽस्मि विवस्वते ग्रहेशाय। अम्बरचूडामणये दिग्वनिताकर्णपूराय। जयति जनानन्दकरः करनिकरनिरस्ततिमिरसङ्घातः। लोकालोकालोकः कमलारुणमण्डलः सूर्यः। प्रतिबोधितकमलवनः कृतघटनश्चक्रवाकमिथुनानां। दर्शितसमस्तभुवनः परहितनिरतो रविः सदा जयति। अपनयतु सकलकलिकृतमलपटलं सप्रतप्तकनकाभः। अरविन्दवृन्दविघटनपटुतरकिरणोत्करः सविता। उदयाद्रिचारुचामरहरितहयखुरपरिहितरेणुराग। हरितहयहरितपरिकर गगनाङ्गनदीपक नमस्तेस्तु। उदितवति त्वयि विकसितमुकुलयति समस्तमस्तमितबिम्बे। नयन्यस्मिन् दिनकरसकलं कमलायते भुवनं। जयति रविरुदय समगे बालातपः कनकसन्निभो यस्य। कुसुमाञ्जलिरिव जलधौ तरन्ति रथसप्तयः सप्त। आर्याः साम्बपुरे सप्त आकाशात् पतिता भुवि। यस्य कण्ठे गृहे वापि न स लक्ष्म्या वियुज्यते। आर्यः सप्त सदा यस्तु सप्तम्यां सप्तधा जपेत्। तस्य गेहं च दीपं च पदमासत्यं न मुञ्चति। निधिरेष दरिद्राणां रोगिणां परमौषधम्। सिद्धिः सकलकार्याणां गाथेयं संसृतारवे। शुकतुण्डच्छवे सवितुश्चण्डरुचेः पुण्डरीकवनबन्धोः मण्डलमुदितं वन्दे कुण्डलमाखण्डलाशायाः। यस्योदयास्तसमये सुरमुकुटनिगृष्टचरणकमलोऽपि कुरुतेऽञ्जलिं त्रिनेत्रः स जयति धाम्नां निधिः सूर्यः। उदयाचलतिलकाय प्रणतोऽस्मि विवस्वते ग्रहेशाय। अम्बरचूडामणये दिग्वनिताकर्णपूराय। जयति जनानन्दकरः करनिकरनिरस्ततिमिरसङ्घातः। लोकालोकालोकः कमलारुणमण्डलः सूर्यः। प्रतिबोधितकमलवनः कृतघटनश्चक्रवाकमिथुनानां। दर्शितसमस्तभुवनः परहितनिरतो रविः सदा जयति। अपनयतु सकलकलिकृतमलपटलं सप्रतप्तकनकाभः। अरविन्दवृन्दविघटनपटुतरकिरणोत्करः सविता। उदयाद्रिचारुचामरहरितहयखुरपरिहितरेणुराग। हरितहयहरितपरिकर गगनाङ्गनदीपक नमस्तेस्तु। उदितवति त्वयि विकसितमुकुलयति समस्तमस्तमितबिम्बे। नयन्यस्मिन् दिनकरसकलं कमलायते भुवनं। जयति रविरुदय समगे बालातपः कनकसन्निभो यस्य। कुसुमाञ्जलिरिव जलधौ तरन्ति रथसप्तयः सप्त। आर्याः साम्बपुरे सप्त
आकाशात् पतिता भुवि यस्य कंठे गृहे वापि न स लक्ष्म्या वियुज्यते आर्यः सप्त सदा यस्तु सप्तम्यां सप्तधा जपेत् तस्य गेहं च दीपं च पदमासत्यं न मुञ्चति निधिरेष दरिद्राणां रोगिणां परमौषधं सिद्धिः सकलकार्याणां गाथेयं संसृतारवे शुकतुण्डच्छवे सवितुश्चण्डरुचेः पुण्डरीकवनबन्धोः मण्डलमुदितं वन्दे कुण्डलमाखण्डलाशायाः यस्योदयास्तसमये सुरमुकुटनिगृष्टचरणकमलोऽपि कुरुतेऽञ्जलिं त्रिनेत्रः स जयति धाम्नां निधिः सूर्यः उदयाचलतिलकाय प्रणतोऽस्मि विवस्वते ग्रहेशाय अम्बरचूडामणये दिग्वनिताकर्णपूराय जयति जनानन्दकरः करनिकरनिरस्ततिमिरसङ्घातः लोकालोकालोकः कमलारुणमण्डलः सूर्यः प्रतिबोधितकमलवनः कृतघटनश्चक्रवाकमिथुनानां दर्शितसमस्तभुवनः परहितनिरतो रविः सदा जयति अपनयतु सकलकलिकृतमलपटलं सप्रतप्तकनकाभः अरविन्दवृन्दविघटनपटुतरकिरणोत्करः सविता उदयाद्रिचारुचामरहरितहयखुरपरिहितरेणुराग हरितहय हरितपरिकर गगनाङ्गनदीपक नमस्तेस्तु उदितवति त्वयि विकसितमुकुलयति समस्तमस्तमितबिम्बे नयन्यस्मिन् दिनकरसकलं कमलायते भुवनं जयति रविरुदय समगे बालातपः कनकसन्निभो यस्य कुसुमाञ्जलिरिव जलधौ तरन्ति रथ सप्तयः सप्त आर्याः साम्बपुरे सप्त आकाशात् पतिता भुवि यस्य कंठे गृहे वापि न स लक्ष्म्या वियुज्यते आर्यः सप्त सदा यस्तु सप्तम्यां सप्तधा जपेत् तस्य गेहं च दीपं च पदमासत्यं न मुञ्चति निधिरेष दरिद्राणां रोगिणां परमौषधं सिद्धिः सकलकार्याणां गाथेयं संसृतारवे शुकतुण्डच्छवे सवितुश्चण्डरुचेः पुण्डरीकवनबन्धोः मण्डलमुदितं वन्दे कुण्डलमाखण्डलाशायाः यस्योदयास्तसमये सुरमुकुटनिगृष्टचरणकमलोऽपि कुरुतेऽञ्जलिं त्रिनेत्रः स जयति धाम्नां निधिः सूर्यः उदयाचलतिलकाय प्रणतोऽस्मि विवस्वते ग्रहेशाय अम्बरचूडामणये दिग्वनिताकर्णपूराय जयति जनानन्दकरः करनिकरनिरस्ततिमिरसङ्घातः लोकालोकालोकः कमलारुणमण्डलः सूर्यः प्रतिबोधितकमलवनः कृतघटनश्चक्रवाकमिथुनानां दर्शितसमस्तभुवनः परहितनिरतो रविः सदा जयति अपनयतु सकलकलिकृतमलपटलं सप्रतप्तकनकाभः अरविन्दवृन्दविघटनपटुतरकिरणोत्करः सविता उदयाद्रिचारुचामरहरितहयखुरपरिहितरेणुराग हरितहय हरितपरिकर गगनाङ्गनदीपक नमस्तेस्तु
उदितवती त्वयि विकसितमुकुलयति समस्तमस्तमितबिम्बे नयन्यस्मिन् दिनकरसकलं कमलायते भुवनं जयति रविरुदय समगे बालातपः कनकसन्निभो यस्य कुसुमाञ्जलिरिव जलधौ तरन्ति रथ सप्तयः सप्त आर्याः साम्बपुरे सप्त आकाशात् पतिता भुवि यस्य कण्ठे गृहे वापि न स लक्ष्म्या वियुज्यते आर्यः सप्त सदा यस्तु सप्तम्यां सप्तधा जपेत् तस्य गेहं च दीपं च पदमासत्यं न मुञ्चति निधिरेष दरिद्राणां रोगिणां परमौषधं सिद्धिः सकलकार्याणां गाथेयं संसृतारवेः शुकतुण्डच्छवे सवितुश्चण्डरुचेः पुण्डरीकवनबन्धोः मण्डलमुदितं वन्दे कुण्डलमाखण्डलाशायाः यस्योदयास्तसमये सुरमुकुटनिगृष्टचरणकमलोऽपि कुरुतेऽञ्जलिं त्रिनेत्रः स जयति धाम्नां निधिः सूर्यः उदयाचलतिलकाय प्रणतोऽस्मि विवस्वते ग्रहेशाय अम्बरचूडामणये दिग्वनिताकर्णपूराय जयति जनानन्दकरः करनिकरनिरस्ततिमिरसङ्घातः लोकालोकालोकः कमलारुणमण्डलः सूर्यः प्रतिबोधितकमलवनः कृतघटनश्चक्रवाकमिथुनानां दर्शितसमस्तभुवनः परहितनिरतो रविः सदा जयति अपनयतु सकलकलिकृतमलपटलं सप्रतप्तकनकाभः अरविन्दवृन्दविघटनपटुतरकिरणोत्करः सविता उदयाद्रिचारुचामरहरितहयखुरपरिहितरेणुराग हरितहयहरितपरिकर गगनाङ्गनदीपक नमस्तेस्तु उदितवती त्वयि विकसितमुकुलयति समस्तमस्तमितबिम्बे नयन्यस्मिन् दिनकरसकलं कमलायते भुवनं जयति रविरुदय समगे बालातपः कनकसन्निभो यस्य कुसुमाञ्जलिरिव जलधौ तरन्ति रथ सप्तयः सप्त आर्याः साम्बपुरे सप्त आकाशात् पतिता भुवि यस्य कण्ठे गृहे वापि न स लक्ष्म्या वियुज्यते आर्यः सप्त सदा यस्तु सप्तम्यां सप्तधा जपेत् तस्य गेहं च दीपं च पदमासत्यं न मुञ्चति निधिरेष दरिद्राणां रोगिणां परमौषधं सिद्धिः सकलकार्याणां गाथेयं संसृतारवेः शुकतुण्डच्छवे सवितुश्चण्डरुचेः पुण्डरीकवनबन्धोः मण्डलमुदितं वन्दे कुण्डलमाखण्डलाशायाः यस्योदयास्तसमये सुरमुकुटनिगृष्टचरणकमलोऽपि कुरुतेऽञ्जलिं त्रिनेत्रः स जयति धाम्नां निधिः सूर्यः उदयाचलतिलकाय प्रणतोऽस्मि विवस्वते ग्रहेशाय अम्बरचूडामणये दिग्वनिताकर्णपूराय जयति जनानन्दकरः करनिकरनिरस्ततिमिरसङ्घातः लोकालोकालोकः कमलारुणमण्डलः सूर्यः प्रतिबोधितकमलवनः कृतघटनश्चक्रवाकमिथुनानां
दर्शितसमस्तभुवनः परहितनिरतो रविः सदा जयति अपनयतु सकलकलिकृतमलपटलं सप्रतप्तकनकाभः अरविन्दवृन्दविघटनपटुतरकिरणोत्करः सविता उदयाद्रिचारुचामरहरितहयखुरपरिहितरेणुराग हरितहय हरितपरिकर गगनाङ्गनदीपक नमस्तेस्तु उदितवति त्वयि विकसितमुकुलयति समस्तमस्तमितबिम्बे नयन्यस्मिन् दिनकरसकलं कमलायते भुवनम् जयति रविरुदय समगे बालातपः कनकसन्निभो यस्य कुसुमाञ्जलिरिव जलधौ तरन्ति रथसप्तयः सप्त आर्याः साम्बपुरे सप्त आकाशात् पतिता भुवि यस्य कंठे गृहे वापि न स लक्ष्म्या वियुज्यते आर्यः सप्त सदा यस्तु सप्तम्यां सप्तधा जपेत् तस्य गेहं च दीपं च पदमासत्यं न मुञ्चति निधिरेष दरिद्राणां रोगिणां परमौषधं सिद्धिः सकलकार्याणां गाथेयं संसृतारवेः शुकतुण्डच्छवे सवितुश्चण्डरुचेः पुण्डरीकवनबन्धोः मण्डलमुदितं वन्दे कुण्डलमाखण्डलाशायाः यस्योदयास्तसमये सुरमुकुटनिगृष्टचरणकमलोऽपि कुरुतेऽञ्जलिं त्रिनेत्रः स जयति धाम्नां निधिः सूर्यः उदयाचलतिलकाय प्रणतोऽस्मि विवस्वते ग्रहेशाय अम्बरचूडामणये दिग्वनिताकर्णपूराय जयति जनानन्दकरः करनिकरनिरस्ततिमिरसङ्घातः लोकालोकालोकः कमलारुणमण्डलः सूर्यः प्रतिबोधितकमलवनः कृतघटनश्चक्रवाकमिथुनानां दर्शितसमस्तभुवनः परहितनिरतो रविः सदा जयति अपनयतु सकलकलिकृतमलपटलं सप्रतप्तकनकाभः अरविन्दवृन्दविघटनपटुतरकिरणोत्करः सविता उदयाद्रिचारुचामरहरितहयखुरपरिहितरेणुराग हरितहय हरितपरिकर गगनाङ्गनदीपक नमस्तेस्तु उदितवति त्वयि विकसितमुकुलयति समस्तमस्तमितबिम्बे नयन्यस्मिन् दिनकरसकलं कमलायते भुवनम् जयति रविरुदय समगे बालातपः कनकसन्निभो यस्य कुसुमाञ्जलिरिव जलधौ तरन्ति रथसप्तयः सप्त आर्याः साम्बपुरे सप्त आकाशात् पतिता भुवि यस्य कंठे गृहे वापि न स लक्ष्म्या वियुज्यते आर्यः सप्त सदा यस्तु सप्तम्यां सप्तधा जपेत् तस्य गेहं च दीपं च पदमासत्यं न मुञ्चति निधिरेष दरिद्राणां रोगिणां परमौषधं सिद्धिः सकलकार्याणां गाथेयं संसृतारवेः शुकतुण्डच्छवे सवितुश्चण्डरुचेः पुण्डरीकवनबन्धोः मण्डलमुदितं वन्दे कुण्डलमाखण्डलाशायाः यस्योदयास्तसमये सुरमुकुटनिगृष्टचरणकमलोऽपि
कुरुतेऽञ्जलिं त्रिनेत्रः स जयति धाम्नां निधिः सूर्यः उदयाचलतिलकाय प्रणतोऽस्मि विवस्वते ग्रहेशाय अम्बरचूडामणये दिग्वनिताकर्णपूराय जयति जनानन्दकरः करनिकरनिरस्ततिमिरसङ्घातः लोकालोकालोकः कमलारुणमण्डलः सूर्यः प्रतिबोधितकमलवनः कृतघटनश्चक्रवाकमिथुनानां दर्शितसमस्तभुवनः परहितनिरतो रविः सदा जयति अपनयतु सकलकलिकृतमलपटलं सप्रतप्तकनकाभः अरविन्दवृन्दविघटनपटुतरकिरणोत्करः सविता उदयाद्रिचारुचामरहरितहयखुरपरिहितरेणुराग हरितहयहरितपरिकर गगनाङ्गनदीपक नमस्तेस्तु उदितवति त्वयि विकसितमुकुलयति समस्तमस्तमितबिम्बे नयन्यस्मिन् दिनकरसकलं कमलायते भुवनं जयति रविरुदय समगे बालातपः कनकसन्निभो यस्य कुसुमाञ्जलिरिव जलधौ तरन्ति रथसप्तयः सप्त आर्याः साम्बपुरे सप्त आकाशात् पतिता भुवि यस्य कण्ठे गृहे वापि न स लक्ष्म्या वियुज्यते आर्यः सप्त सदा यस्तु सप्तम्यां सप्तधा जपेत् तस्य गेहं च दीपं च पदमासत्यं न मुञ्चति निधिरेष दरिद्राणां रोगिणां परमौषधं सिद्धिः सकलकार्याणां गाथेयं संसृतारवे शुकतुण्डच्छवे सवितुश्चण्डरुचेः पुण्डरीकवनबन्धोः मण्डलमुदितं वन्दे कुण्डलमाखण्डलाशायाः यस्योदयास्तसमये सुरमुकुटनिगृष्टचरणकमलोऽपि कुरुतेऽञ्जलिं त्रिनेत्रः स जयति धाम्नां निधिः सूर्यः उदयाचलतिलकाय प्रणतोऽस्मि विवस्वते ग्रहेशाय अम्बरचूडामणये दिग्वनिताकर्णपूराय जयति जनानन्दकरः करनिकरनिरस्ततिमिरसङ्घातः लोकालोकालोकः कमलारुणमण्डलः सूर्यः प्रतिबोधितकमलवनः कृतघटनश्चक्रवाकमिथुनानां दर्शितसमस्तभुवनः परहितनिरतो रविः सदा जयति अपनयतु सकलकलिकृतमलपटलं सप्रतप्तकनकाभः अरविन्दवृन्दविघटनपटुतरकिरणोत्करः सविता उदयाद्रिचारुचामरहरितहयखुरपरिहितरेणुराग हरितहयहरितपरिकर गगनाङ्गनदीपक नमस्तेस्तु उदितवति त्वयि विकसितमुकुलयति समस्तमस्तमितबिम्बे नयन्यस्मिन् दिनकरसकलं कमलायते भुवनं जयति रविरुदय समगे बालातपः कनकसन्निभो यस्य कुसुमाञ्जलिरिव जलधौ तरन्ति रथसप्तयः सप्त आर्याः साम्बपुरे सप्त आकाशात् पतिता भुवि यस्य कण्ठे गृहे वापि न स लक्ष्म्या वियुज्यते आर्यः सप्त सदा यस्तु सप्तम्यां सप्तधा जपेत् तस्य गेहं च दीपं च पदमासत्यं न मुञ्चति निधिरेष दरिद्राणां
रोगिणां परमौषधं सिद्धिः सकलकार्याणां गाथेयं संसृतारवेः शुकतुण्डच्छवे सवितुश्चण्डरुचेः पुण्डरीकवनबन्धोः मण्डलमुदितं वन्दे कुण्डलमाखण्डलाशायाः यस्योदयास्तसमये सुरमुकुटनिगृष्टचरणकमलोऽपि कुरुतेऽञ्जलिं त्रिनेत्रः स जयति धाम्नां निधिः सूर्यः उदयाचलतिलकाय प्रणतोऽस्मि विवस्वते ग्रहेशाय अम्बरचूडामणये दिग्वनिताकर्णपूराय जयति जनानन्दकरः करनिकरनिरस्ततिमिरसङ्घातः लोकालोकालोकः कमलारुणमण्डलः सूर्यः प्रतिबोधितकमलवनः कृतघटनश्चक्रवाकमिथुनानां दर्शितसमस्तभुवनः परहितनिरतो रविः सदा जयति अपनयतु सकलकलिकृतमलपटलं सप्रतप्तकनकाभः अरविन्दवृन्दविघटनपटुतरकिरणोत्करः सविता उदयाद्रिचारुचामरहरितहयखुरपरिहितरेणुराग हरितहयहरितपरिकर गगनाङ्गनदीपकनमस्तेस्तु उदितवति त्वयि विकसितमुकुलयति समस्तमस्तमितबिम्बे नयन्यस्मिन् दिनकरसकलं कमलायते भुवनं जयति रविरुदयसमगे बालातपः कनकसन्निभो यस्य कुसुमाञ्जलिरिव जलधौ तरन्ति रथसप्तयः सप्त आर्याः साम्बपुरे सप्त आकाशात् पतिता भुवि यस्य कण्ठे गृहे वापि न स लक्ष्म्या वियुज्यते आर्यः सप्त सदा यस्तु सप्तम्यां सप्तधा जपेत् तस्य गेहं च दीपं च पदमासत्यं न मुञ्चति निधिरेष दरिद्राणां रोगिणां परमौषधं सिद्धिः सकलकार्याणां गाथेयं संसृतारवेः शुकतुण्डच्छवे सवितुश्चण्डरुचेः पुण्डरीकवनबन्धोः मण्डलमुदितं वन्दे कुण्डलमाखण्डलाशायाः यस्योदयास्तसमये सुरमुकुटनिगृष्टचरणकमलोऽपि कुरुतेऽञ्जलिं त्रिनेत्रः स जयति धाम्नां निधिः सूर्यः उदयाचलतिलकाय प्रणतोऽस्मि विवस्वते ग्रहेशाय अम्बरचूडामणये दिग्वनिताकर्णपूराय जयति जनानन्दकरः करनिकरनिरस्ततिमिरसङ्घातः लोकालोकालोकः कमलारुणमण्डलः सूर्यः प्रतिबोधितकमलवनः कृतघटनश्चक्रवाकमिथुनानां दर्शितसमस्तभुवनः परहितनिरतो रविः सदा जयति अपनयतु सकलकलिकृतमलपटलं सप्रतप्तकनकाभः अरविन्दवृन्दविघटनपटुतरकिरणोत्करः सविता उदयाद्रिचारुचामरहरितहयखुरपरिहितरेणुराग हरितहयहरितपरिकर गगनाङ्गनदीपकनमस्तेस्तु उदितवति त्वयि विकसितमुकुलयति समस्तमस्तमितबिम्बे नयन्यस्मिन् दिनकरसकलं कमलायते भुवनं जयति रविरुदयसमगे बालातपः कनकसन्निभो यस्य कुसुमाञ्जलिरिव जलधौ तरन्ति रथसप्तयः सप्त
आर्याः साम्बपुरे सप्त आकाशात् पतिता भुवि यस्य कंठे गृहे वापि न स लक्ष्म्या वियुज्यते। आर्यः सप्त सदा यस्तु सप्तम्यां सप्तधा जपेत् तस्य गेहं च दीपं च पदमासत्यं न मुञ्चति। निधिरेष दरिद्राणां रोगिणां परमौषधं सिद्धिः सकलकार्याणां गाथेयं संसृतारवे। शुकतुण्डच्छवे सवितुश्चण्डरुचेः पुण्डरीकवनबन्धोः मण्डलमुदितं वन्दे कुण्डलमाखण्डलाशायाः। यस्योदयास्तसमये सुरमुकुटनिगृष्टचरणकमलोऽपि कुरुतेऽञ्जलिं त्रिनेत्रः स जयति धाम्नां निधिः सूर्यः। उदयाचलतिलकाय प्रणतोऽस्मि विवस्वते ग्रहेशाय अम्बरचूडामणये दिग्वनिताकर्णपूराय। जयति जनानन्दकरः करनिकरनिरस्ततिमिरसङ्घातः लोकालोकालोकः कमलारुणमण्डलः सूर्यः। प्रतिबोधितकमलवनः कृतघटनश्चक्रवाकमिथुनानां दर्शितसमस्तभुवनः परहितनिरतो रविः सदा जयति। अपनयतु सकलकलिकृतमलपटलं सप्रतप्तकनकाभः अरविन्दवृन्दविघटनपटुतरकिरणोत्करः सविता। उदयाद्रिचारुचामर हरितहयखुरपरिहितरेणुराग हरितहय हरितपरिकर गगनाङ्गनदीपक नमस्तेस्तु। उदितवति त्वयि विकसितमुकुलयति समस्तमस्तमितबिम्बे नयन्यस्मिन् दिनकरसकलं कमलायते भुवनं। जयति रविरुदय समगे बालातपः कनकसन्निभो यस्य कुसुमाञ्जलिरिव जलधौ तरन्ति रथसप्तयः सप्त। आर्याः साम्बपुरे सप्त आकाशात् पतिता भुवि यस्य कंठे गृहे वापि न स लक्ष्म्या वियुज्यते। आर्यः सप्त सदा यस्तु सप्तम्यां सप्तधा जपेत् तस्य गेहं च दीपं च पदमासत्यं न मुञ्चति। निधिरेष दरिद्राणां रोगिणां परमौषधं सिद्धिः सकलकार्याणां गाथेयं संसृतारवे। शुकतुण्डच्छवे सवितुश्चण्डरुचेः पुण्डरीकवनबन्धोः मण्डलमुदितं वन्दे कुण्डलमाखण्डलाशायाः। यस्योदयास्तसमये सुरमुकुटनिगृष्टचरणकमलोऽपि कुरुतेऽञ्जलिं त्रिनेत्रः स जयति धाम्नां निधिः सूर्यः। उदयाचलतिलकाय प्रणतोऽस्मि विवस्वते ग्रहेशाय अम्बरचूडामणये दिग्वनिताकर्णपूराय। जयति जनानन्दकरः करनिकरनिरस्ततिमिरसङ्घातः लोकालोकालोकः कमलारुणमण्डलः सूर्यः। प्रतिबोधितकमलवनः कृतघटनश्चक्रवाकमिथुनानां दर्शितसमस्तभुवनः परहितनिरतो रविः सदा जयति। अपनयतु सकलकलिकृतमलपटलं सप्रतप्तकनकाभः अरविन्दवृन्दविघटनपटुतरकिरणोत्करः सविता। उदयाद्रिचारुचामर हरितहयखुरपरिहितरेणुराग हरितहय हरितपरिकर
गगनाङ्गनदीपकनमस्तेस्तु उदितवति त्वयि विकसितमुकुलयति समस्तमस्तमितबिम्बे नयन्यस्मिन् दिनकरसकलं कमलायते भुवनम् जयति रविरुदय समगे बालातपः कनकसन्निभो यस्य कुसुमाञ्जलिरिव जलधौ तरन्ति रथ सप्तयः सप्त आर्याः साम्बपुरे सप्त आकाशात् पतिता भुवि यस्य कण्ठे गृहे वापि न स लक्ष्म्या वियुज्यते आर्यः सप्त सदा यस्तु सप्तम्यां सप्तधा जपेत् तस्य गेहं च दीपं च पदमासत्यं न मुञ्चति निधिरेष दरिद्राणां रोगिणां परमौषधं सिद्धिः सकलकार्याणां गाथेयं संसृतारवेः शुकतुण्डच्छवे सवितुश्चण्डरुचेः पुण्डरीकवनबन्धोः मण्डलमुदितं वन्दे कुण्डलमाखण्डलाशायाः यस्योदयास्तसमये सुरमुकुटनिगृष्टचरणकमलोऽपि कुरुतेऽञ्जलिं त्रिनेत्रः स जयति धाम्नां निधिः सूर्यः उदयाचलतिलकाय प्रणतोऽस्मि विवस्वते ग्रहेशाय अम्बरचूडामणये दिग्वनिताकर्णपूराय जयति जनानन्दकरः करनिकरनिरस्ततिमिरसङ्घातः लोकालोकालोकः कमलारुणमण्डलः सूर्यः प्रतिबोधितकमलवनः कृतघटनश्चक्रवाकमिथुनानां दर्शितसमस्तभुवनः परहितनिरतो रविः सदा जयति अपनयतु सकलकलिकृतमलपटलं सप्रतप्तकनकाभः अरविन्दवृन्दविघटनपटुतरकिरणोत्करः सविता उदयाद्रिचारुचामरहरितहयखुरपरिहितरेणुराग हरितहयहरितपरिकर गगनाङ्गनदीपकनमस्तेस्तु उदितवति त्वयि विकसितमुकुलयति समस्तमस्तमितबिम्बे नयन्यस्मिन् दिनकरसकलं कमलायते भुवनम् जयति रविरुदय समगे बालातपः कनकसन्निभो यस्य कुसुमाञ्जलिरिव जलधौ तरन्ति रथ सप्तयः सप्त आर्याः साम्बपुरे सप्त आकाशात् पतिता भुवि यस्य कण्ठे गृहे वापि न स लक्ष्म्या वियुज्यते आर्यः सप्त सदा यस्तु सप्तम्यां सप्तधा जपेत् तस्य गेहं च दीपं च पदमासत्यं न मुञ्चति निधिरेष दरिद्राणां रोगिणां परमौषधं सिद्धिः सकलकार्याणां गाथेयं संसृतारवेः शुकतुण्डच्छवे सवितुश्चण्डरुचेः पुण्डरीकवनबन्धोः मण्डलमुदितं वन्दे कुण्डलमाखण्डलाशायाः यस्योदयास्तसमये सुरमुकुटनिगृष्टचरणकमलोऽपि कुरुतेऽञ्जलिं त्रिनेत्रः स जयति धाम्नां निधिः सूर्यः उदयाचलतिलकाय प्रणतोऽस्मि विवस्वते ग्रहेशाय अम्बरचूडामणये दिग्वनिताकर्णपूराय जयति जनानन्दकरः करनिकरनिरस्ततिमिरसङ्घातः लोकालोकालोकः कमलारुणमण्डलः सूर्यः प्रतिबोधितकमलवनः कृतघटनश्चक्रवाकमिथुनानां
चक्रवाकमिथुनानां दर्शितसमस्तभुवनः परहितनिरतो रविः सदा जयति। अपनयतु सकलकलिकृतमलपटलं सप्रतप्तकनकाभः अरविन्दवृन्दविघटनपटुतरकिरणोत्करः सविता उदयाद्रिचारुचामरहरितहयखुरपरिहितरेणुराग हरितहयहरितपरिकर गगनाङ्गनदीपक नमस्तेस्तु। उदितवति त्वयि विकसितमुकुलयति समस्तमस्तमितबिम्बे नयन्यस्मिन् दिनकरसकलं कमलायते भुवनं। जयति रविरुदय समगे बालातपः कनकसन्निभो यस्य कुसुमाञ्जलिरिव जलधौ तरन्ति रथसप्तयः सप्त। आर्याः साम्बपुरे सप्त आकाशात् पतिता भुवि यस्य कंठे गृहे वापि न स लक्ष्म्या वियुज्यते। आर्यः सप्त सदा यस्तु सप्तम्यां सप्तधा जपेत् तस्य गेहं च दीपं च पदमासत्यं न मुञ्चति। निधिरेष दरिद्राणां रोगिणां परमौषधं सिद्धिः सकलकार्याणां गाथेयं संसृतारवेः। शुकतुण्डच्छवे सवितुश्चण्डरुचेः पुण्डरीकवनबन्धोः मण्डलमुदितं वन्दे कुण्डलमाखण्डलाशायाः। यस्योदयास्तसमये सुरमुकुटनिगृष्टचरणकमलोऽपि कुरुतेऽञ्जलिं त्रिनेत्रः स जयति धाम्नां निधिः सूर्यः। उदयाचलतिलकाय प्रणतोऽस्मि विवस्वते ग्रहेशाय अम्बरचूडामणये दिग्वनिताकर्णपूराय। जयति जनानन्दकरः करनिकरनिरस्ततिमिरसङ्घातः लोकालोकालोकः कमलारुणमण्डलः सूर्यः। प्रतिबोधितकमलवनः कृतघटनश्चक्रवाकमिथुनानां दर्शितसमस्तभुवनः परहितनिरतो रविः सदा जयति। अपनयतु सकलकलिकृतमलपटलं सप्रतप्तकनकाभः अरविन्दवृन्दविघटनपटुतरकिरणोत्करः सविता उदयाद्रिचारुचामरहरितहयखुरपरिहितरेणुराग हरितहयहरितपरिकर गगनाङ्गनदीपक नमस्तेस्तु। उदितवति त्वयि विकसितमुकुलयति समस्तमस्तमितबिम्बे नयन्यस्मिन् दिनकरसकलं कमलायते भुवनं। जयति रविरुदय समगे बालातपः कनकसन्निभो यस्य कुसुमाञ्जलिरिव जलधौ तरन्ति रथसप्तयः सप्त। आर्याः साम्बपुरे सप्त आकाशात् पतिता भुवि यस्य कंठे गृहे वापि न स लक्ष्म्या वियुज्यते। आर्यः सप्त सदा यस्तु सप्तम्यां सप्तधा जपेत् तस्य गेहं च दीपं च पदमासत्यं न मुञ्चति। निधिरेष दरिद्राणां रोगिणां परमौषधं सिद्धिः सकलकार्याणां गाथेयं संसृतारवेः। शुकतुण्डच्छवे सवितुश्चण्डरुचेः पुण्डरीकवनबन्धोः मण्डलमुदितं वन्दे कुण्डलमाखण्डलाशायाः। यस्योदयास्तसमये सुरमुकुटनिगृष्टचरणकमलोऽपि
कुरुतेऽञ्जलिं त्रिनेत्रः स जयति धाम्नां निधिः सूर्यः उदयाचलतिलकाय प्रणतोऽस्मि विवस्वते ग्रहेशाय अम्बरचूडामणये दिग्वनिताकर्णपूराय जयति जनानन्दकरः करनिकरनिरस्ततिमिरसङ्घातः लोकालोकालोकः कमलारुणमण्डलः सूर्यः प्रतिबोधितकमलवनः कृतघटनश्चक्रवाकमिथुनानां दर्शितसमस्तभुवनः परहितनिरतो रविः सदा जयति अपनयतु सकलकलिकृतमलपटलं सप्रतप्तकनकाभः अरविन्दवृन्दविघटनपटुतरकिरणोत्करः सविता उदयाद्रिचारुचामरहरितहयखुरपरिहितरेणुराग हरितहयहरितपरिकर गगनाङ्गनदीपकनमस्तेस्तु उदितवति त्वयि विकसितमुकुलयति समस्तमस्तमितबिम्बे नयन्यस्मिन् दिनकरसकलं कमलायते भुवनं जयति रविरुदयसमगे बालातपः कनकसन्निभो यस्य कुसुमाञ्जलिरिव जलधौ तरन्ति रथसप्तयः सप्त आर्याः साम्बपुरे सप्त आकाशात् पतिता भुवि यस्य कण्ठे गृहे वापि न स लक्ष्म्या वियुज्यते आर्यः सप्त सदा यस्तु सप्तम्यां सप्तधा जपेत् तस्य गेहं च दीपं च पदमासत्यं न मुञ्चति निधिरेष दरिद्राणां रोगिणां परमौषधं सिद्धिः सकलकार्याणां गाथेयं संसृतारवेः शुकतुण्डच्छवे सवितुश्चण्डरुचेः पुण्डरीकवनबन्धोः मण्डलमुदितं वन्दे कुण्डलमाखण्डलाशायाः यस्योदयास्तसमये सुरमुकुटनिगृष्टचरणकमलोऽपि कुरुतेऽञ्जलिं त्रिनेत्रः स जयति धाम्नां निधिः सूर्यः उदयाचलतिलकाय प्रणतोऽस्मि विवस्वते ग्रहेशाय अम्बरचूडामणये दिग्वनिताकर्णपूराय जयति जनानन्दकरः करनिकरनिरस्ततिमिरसङ्घातः लोकालोकालोकः कमलारुणमण्डलः सूर्यः प्रतिबोधितकमलवनः कृतघटनश्चक्रवाकमिथुनानां दर्शितसमस्तभुवनः परहितनिरतो रविः सदा जयति अपनयतु सकलकलिकृतमलपटलं सप्रतप्तकनकाभः अरविन्दवृन्दविघटनपटुतरकिरणोत्करः सविता उदयाद्रिचारुचामरहरितहयखुरपरिहितरेणुराग हरितहयहरितपरिकर गगनाङ्गनदीपकनमस्तेस्तु उदितवति त्वयि विकसितमुकुलयति समस्तमस्तमितबिम्बे नयन्यस्मिन् दिनकरसकलं कमलायते भुवनं जयति रविरुदयसमगे बालातपः कनकसन्निभो यस्य कुसुमाञ्जलिरिव जलधौ तरन्ति रथसप्तयः सप्त आर्याः साम्बपुरे सप्त आकाशात् पतिता भुवि यस्य कण्ठे गृहे वापि न स लक्ष्म्या वियुज्यते आर्यः सप्त सदा यस्तु सप्तम्यां सप्तधा जपेत् तस्य गेहं च दीपं च पदमासत्यं न मुञ्चति निधिरेष दरिद्राणां
रोगिणां परमौषधं सिद्धिः सकलकार्याणां गाथेयं संसृतारवे शुकतुण्डच्छवे सवितुश्चण्डरुचेः पुण्डरीकवनबन्धोः मण्डलमुदितं वन्दे कुण्डलमाखण्डलाशायाः यस्योदयास्तसमये सुरमुकुटनिगृष्टचरणकमलोऽपि कुरुतेऽञ्जलिं त्रिनेत्रः स जयति धाम्नां निधिः सूर्यः उदयाचलतिलकाय प्रणतोऽस्मि विवस्वते ग्रहेशाय अम्बरचूडामणये दिग्वनिताकर्णपूराय जयति जनानन्दकरः करनिकरनिरस्ततिमिरसङ्घातः लोकालोकालोकः कमलारुणमण्डलः सूर्यः प्रतिबोधितकमलवनः कृतघटनश्चक्रवाकमिथुनानां दर्शितसमस्तभुवनः परहितनिरतो रविः सदा जयति अपनयतु सकलकलिकृतमलपटलं सप्रतप्तकनकाभः अरविन्दवृन्दविघटनपटुतरकिरणोत्करः सविता उदयाद्रिचारुचामरहरितहयखुरपरिहितरेणुराग हरितहय हरितपरिकर गगनाङ्गनदीपक नमस्तेस्तु उदितवति त्वयि विकसितमुकुलयति समस्तमस्तमितबिम्बे नयन्यस्मिन् दिनकरसकलं कमलायते भुवनं जयति रविरुदयसमगे बालातपः कनकसन्निभो यस्य कुसुमाञ्जलिरिव जलधौ तरन्ति रथसप्तयः सप्त आर्याः साम्बपुरे सप्त आकाशात् पतिता भुवि यस्य कण्ठे गृहे वापि न स लक्ष्म्या वियुज्यते आर्यः सप्त सदा यस्तु सप्तम्यां सप्तधा जपेत् तस्य गेहं च दीपं च पदमासत्यं न मुञ्चति निधिरेष दरिद्राणां रोगिणां परमौषधं सिद्धिः सकलकार्याणां गाथेयं संसृतारवे शुकतुण्डच्छवे सवितुश्चण्डरुचेः पुण्डरीकवनबन्धोः मण्डलमुदितं वन्दे कुण्डलमाखण्डलाशायाः यस्योदयास्तसमये सुरमुकुटनिगृष्टचरणकमलोऽपि कुरुतेऽञ्जलिं त्रिनेत्रः स जयति धाम्नां निधिः सूर्यः उदयाचलतिलकाय प्रणतोऽस्मि विवस्वते ग्रहेशाय अम्बरचूडामणये दिग्वनिताकर्णपूराय जयति जनानन्दकरः करनिकरनिरस्ततिमिरसङ्घातः लोकालोकालोकः कमलारुणमण्डलः सूर्यः प्रतिबोधितकमलवनः कृतघटनश्चक्रवाकमिथुनानां दर्शितसमस्तभुवनः परहितनिरतो रविः सदा जयति अपनयतु सकलकलिकृतमलपटलं सप्रतप्तकनकाभः अरविन्दवृन्दविघटनपटुतरकिरणोत्करः सविता उदयाद्रिचारुचामरहरितहयखुरपरिहितरेणुराग हरितहय हरितपरिकर गगनाङ्गनदीपक नमस्तेस्तु उदितवति त्वयि विकसितमुकुलयति समस्तमस्तमितबिम्बे नयन्यस्मिन् दिनकरसकलं कमलायते भुवनं जयति रविरुदयसमगे बालातपः कनकसन्निभो यस्य कुसुमाञ्जलिरिव जलधौ तरन्ति रथसप्तयः सप्त
आर्याः साम्बपुरे सप्त आकाशात् पतिता भुवि यस्य कंठे गृहे वापि न स लक्ष्म्या वियुज्यते। आर्यः सप्त सदा यस्तु सप्तम्यां सप्तधा जपेत् तस्य गेहं च दीपं च पदमासत्यं न मुञ्चति। निधिरेष दरिद्राणां रोगिणां परमौषधं सिद्धिः सकलकार्याणां गाथेयं संसृतारवेः। शुकतुण्डच्छवे सवितुश्चण्डरुचेः पुण्डरीकवनबन्धोः मण्डलमुदितं वन्दे कुण्डलमाखण्डलाशायाः। यस्योदयास्तसमये सुरमुकुटनिगृष्टचरणकमलोऽपि कुरुतेऽञ्जलिं त्रिनेत्रः स जयति धाम्नां निधिः सूर्यः। उदयाचलतिलकाय प्रणतोऽस्मि विवस्वते ग्रहेशाय अम्बरचूडामणये दिग्वनिताकर्णपूराय। जयति जनानन्दकरः करनिकरनिरस्ततिमिरसङ्घातः लोकालोकालोकः कमलारुणमण्डलः सूर्यः। प्रतिबोधितकमलवनः कृतघटनश्चक्रवाकमिथुनानां दर्शितसमस्तभुवनः परहितनिरतो रविः सदा जयति। अपनयतु सकलकलिकृतमलपटलं सप्रतप्तकनकाभः अरविन्दवृन्दविघटनपटुतरकिरणोत्करः सविता। उदयाद्रिचारुचामर हरितहयखुरपरिहितरेणुराग हरितहयहरितपरिकर गगनाङ्गनदीपक नमस्तेस्तु। उदितवति त्वयि विकसितमुकुलयति समस्तमस्तमितबिम्बे नयन्यस्मिन् दिनकरसकलं कमलायते भुवनं। जयति रविरुदय समगे बालातपः कनकसन्निभो यस्य कुसुमाञ्जलिरिव जलधौ तरन्ति रथसप्तयः सप्त। आर्याः साम्बपुरे सप्त आकाशात् पतिता भुवि यस्य कंठे गृहे वापि न स लक्ष्म्या वियुज्यते। आर्यः सप्त सदा यस्तु सप्तम्यां सप्तधा जपेत् तस्य गेहं च दीपं च पदमासत्यं न मुञ्चति। निधिरेष दरिद्राणां रोगिणां परमौषधं सिद्धिः सकलकार्याणां गाथेयं संसृतारवेः। शुकतुण्डच्छवे सवितुश्चण्डरुचेः पुण्डरीकवनबन्धोः मण्डलमुदितं वन्दे कुण्डलमाखण्डलाशायाः। यस्योदयास्तसमये सुरमुकुटनिगृष्टचरणकमलोऽपि कुरुतेऽञ्जलिं त्रिनेत्रः स जयति धाम्नां निधिः सूर्यः। उदयाचलतिलकाय प्रणतोऽस्मि विवस्वते ग्रहेशाय अम्बरचूडामणये दिग्वनिताकर्णपूराय। जयति जनानन्दकरः करनिकरनिरस्ततिमिरसङ्घातः लोकालोकालोकः कमलारुणमण्डलः सूर्यः। प्रतिबोधितकमलवनः कृतघटनश्चक्रवाकमिथुनानां दर्शितसमस्तभुवनः परहितनिरतो रविः सदा जयति। अपनयतु सकलकलिकृतमलपटलं सप्रतप्तकनकाभः अरविन्दवृन्दविघटनपटुतरकिरणोत्करः सविता। उदयाद्रिचारुचामर हरितहयखुरपरिहितरेणुराग हरितहयहरितपरिकर
गगनाङ्गनदीपकनमस्तेस्तु उदितवती त्वयि विकसितमुकुलयति समस्तमस्तमितबिम्बे नयन्यस्मिन् दिनकरसकलं कमलायते भुवनम् जयति रविरुदय समगे बालातपः कनकसन्निभो यस्य कुसुमाञ्जलिरिव जलधौ तरन्ति रथ सप्तयः सप्त आर्याः साम्बपुरे सप्त आकाशात् पतिता भुवि यस्य कंठे गृहे वापि न स लक्ष्म्या वियुज्यते आर्यः सप्त सदा यस्तु सप्तम्यां सप्तधा जपेत् तस्य गेहं च दीपं च पदमासत्यं न मुञ्चति निधिरेष दरिद्राणां रोगिणां परमौषधं सिद्धिः सकलकार्याणां गाथेयं संसृतारवेः।